सप्तधात्वा जजन्ति सप्तजो नीरावृणस्वाघृतेन स्वाहा अग्नजे सप्तवद इदन्न मम ओम जातवेदसे सुनवामसो ममदाति जतो नदः दिवेदः सनः परिषदति दुर्गाणि विश्वानावे वसिन्धन्दुरिदात्यग्निः तामग्निवर्णान् तपसाज्वलन्तीं वैरोदनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सदरसदरसे नमः अग्ने त्वं वारजानव्यो अस्मान् ध्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवादोकाजतनजातसंयोः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावादुरिदाजवर्षि अग्ने त्रिवन्मनसा गृहाणोऽस्माकं बोध्यविदातनूनां प्रदनाजधकोदहमानमुग्रमग्निगोहवेम परमात्सधस्तादु सनः परिषदति दुर्गाणि विश्वाक्षामद्देवोदितुरिदात्यग्निः प्रत्नोषगमेद्योद्धरेणु तनाच्चहोदानं यष्टसत्सि स्वाञ्जाग्ने तनुवं विप्रजस्वास्मभ्यञ्जसौ भगवानजस्व निषिक्तन्तवेन्द्रविष्णोरणसञ्जरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकयः मातजन्ताम् पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इदं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति वसोर्धाराञ्जुहोति वसोर्मेधारा सटिति वा एषा हूयते घृतस्य वा एनमेषा धारामुष्मिन् लोके ब्रह्मवानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यन्ते जो वसोर्धारा तेजसैवास्मै तेजो वरुन्धेथो कामा वै वसोर्धारा कामानेवावरुन्धे जङ्कामजेत प्राणानस्यान्नाद्यम् लघुपूर्णाहुति